आश्यामकोमलविशालतनुं विचित्रवासोऽवसानम् अरुणोत्पलदामहस्तम् उत्तुङ्गरत्नमकुटं कुटिलाग्रकेशं शास्तारम् इष्टवरदं शरणं प्रपद्ये। शिवपुत्रो महातेजा शिवकार्यधुरन्धरः शिवप्रदः शिवज्ञानी शैवधर्मसुरक्षितः शङ्खधारी सुराध्यक्षः चन्द्रमौली सुरोत्तमः कामेशः कामतेजस्वी कामादिफलसंयुतः कल्याणः कोमलाङ्गश्च कल्याणफलदायकः करुणाब्धिः कर्मदक्षः करुणारससागरः जगत्प्रियो जगद्रक्षो जगदानन्ददायकः जयादिशक्तिसंसेव्यो जना।